नमो नमः। अस्यां संस्कृत ईपीजी पाठशालायां भवतां समेषां हार्दं स्वागतम्। अहं बिहारीलाल शर्मा नवदिल्लीस्थ श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य ज्योतिष विभागे आचार्यो अस्मि। अद्य वयं ज्योतिषशास्त्रस्योद्भवो विकासश्च इत्यस्मिन् विषये ज्योतिषशास्त्रस्य संहितास्कन्धस्य विकासक्रमः इति विषयम् अधिकृत्य पठिष्यामः। अस्य पाठ्यांशस्य कानिचित् पाठ्यांशतत्त्वानि वर्तन्ते। तत्र संहितास्कन्धस्य परिचयः, संहितास्कन्धे विवेच्य विषयाः, संहितास्कन्धस्य महत्त्वं, संहितास्कन्धस्य विशिष्टाः ग्रन्थाः। एतानि सन्ति पाठ्यांशतत्त्वानि। वस्तुतः ज्योतिषशास्त्रं स्कन्धत्रयाधिष्ठितं वर्तते। तेषु त्रिषु स्कन्धेषु संहितास्कन्धस्य महन् महत्त्वम् अस्ति। चक्षुस्वरूपं ज्योतिषशास्त्रं सिद्धान्तसंहिता होरा इति स्कन्धत्रयेण समन्वितमस्ति। ज्योतिषशास्त्रं जगतः शुभाशुभ ज्ञानाय प्रवृत्तम् अस्ति। ज्योतिषशास्त्रस्य सम्बन्धो वेदैः साकम् अस्त्येव। अतः शास्त्रमिदं वेदाङ्गत्वेन अभिमन्यते विद्वद्भिः। यथा सिद्धान्तसंहिता होरा रूपं स्कन्धत्रयात्मकं वेदस्य निर्मलं चक्षुः ज्योतिषशास्त्रम् अनुत्तमम्। अस्य शास्त्रस्य सम्बन्धो वेदाङ्गमिति कथ्यते। अविधेयं च जगतः शुभाशुभ निरूपणम् इति नारदसंहितायां प्रोक्तमस्ति। ज्योतिषशास्त्रस्य महत्त्वाधायकं स्वरूपं स्पष्टीकुर्वता महर्षि पाराशरेणापि उक्तं, भगवान् परमं पुण्यं गुह्यं वेदाङ्गमुत्तमं त्रिस्कन्धं ज्योतिषां होरागणितं संहितेति च बृहत् पाराशर होरा शास्त्रे प्रतिपादितमस्ति। इत्थं हि ज्योतिषशास्त्रं स्कन्धत्रयेषु विभक्तमस्ति। अत्र स्कन्धस्य अर्थः शाखात्वेन गृह्यते। ज्योतिषशास्त्रस्य मूलानि वैदिकसाहित्यं, महाभारतं, पुराणानि च विद्यन्ते। येषु ज्योतिषस्य बीजानि प्राप्यन्ते। प्राक्तनकाले सम्पूर्णमपि ज्योतिषं संहिता इति शब्देन व्यवह्रियते स्म, किन्तु वेदाङ्गकालानन्तरम् अस्य त्रयः भागाः प्रस्फुटिताः, ये स्कन्धत्रयनाम्ना प्रथितिम् अलभन्त। ते सन्ति सिद्धान्तः, संहिता, होरा चेति। आचार्य वराहमिहिरेण स्वबृहत्संहिता ग्रन्थे ज्योतिषशास्त्रं विभागपुरस्सरं विवर्णितं। यथा ज्योतिषशास्त्रम् अनेकभेदविषयं स्कन्धत्रयाधिष्ठितं तत्कात्स्नयोपनयस्य नाम मुनिभिः संकीर्तते संहिता। स्कन्धेऽस्मिन् गणितेन य ग्रहगतिस्तन्त्राविधानस्त्वसौ होरान्योऽङ्गविनिश्चयश्च कथितः स्कन्धस्तृतीयोऽपरः। बृहत् संहितायाम् उपनयनाध्याय एवं तत्र वर्णितं नैक भेद समन्वितं ज्योतिषशास्त्रं त्रिषु स्कन्धेषु संहिता, तंत्रं, होरा चेति विभक्तमस्ति। यत्र समेषां ज्योतिषशास्त्र संबद्ध विषयाणां वर्णनं कृतमस्ति तत् संहिता उच्यते। यत्र गणित माध्यमेन ग्रहाणां गति विषयकं ज्ञानं प्राप्यते तत् तंत्र नाम्ना प्रथितमस्ति। यत्र च जातक फल मुहूर्तादीनां निर्णयः क्रियते तत् तृतीयः स्कन्धः होरा इति नाम्ना प्रसिद्धो अस्ति। आचार्य स्वबृहत् संहिता ग्रन्थे ज्योतिषशास्त्र स्कन्धत्रय विभागं स्पष्टीकरोति। यथा वक्रानुवक्रास्तमयोदयाद्यास्ताराग्रहाणां करणे मयोक्ताः
होरागतं विस्तरसश्च जन्म यात्रा विवाहैः सह पूर्वमुक्तम् प्रश्न प्रतिप्रश्न कथा प्रसंगान् स्वल्पोपयोगान् ग्रह संभवांश्च संत्यज्य फल्गुनी च सारभूतम् भूतार्थमर्थैः सकलैः प्रवक्ष्ये। अर्थात मया वराह मिहिरेण पूर्व विरचिते पंच सिद्धांतिकातिकरण ग्रंथे ताराग्रहाणां भौमादि पंचग्रहाणां वक्रानुवक्र उदयास्तादि वर्णनम कृतमस्ति। अयमस्ति आचार्यस्य सिद्धांत पक्षः। तथा च बृहत् जातक बृहत् विवाह पटलादिषु ग्रंथेषु जन्म यात्रा विवाहादीनां वर्णनम विस्तृत्य कृतमस्ति। अयमस्ति होरा पक्षः। अधुना प्रश्नोत्तर रूपेण समुक्तान् कथा प्रसंगान् गृहीत्वा सूर्यादि ग्रहाणाम् उत्पत्त्यादि विषयान् च संगृह्य समस्त प्राणिनां हित संपादनाय सर्व विषय समन्वितं ग्रंथम एतम् अहं रचयामि। अनेन स्पष्टी भवति अत्र यदाचार्येण ज्योतिष शास्त्रस्य यथा विभागः कृतः तथैव विभागानुसारं ग्रंथ निर्माणम् अपि कृतम्। संहिता स्कंधस्य विषय अस्माभिः विशिष्टं विवेचनं प्रस्तूयमानमस्ति। संहिता स्कंधः ज्योतिष शास्त्रम् अनेक भेद विषयम् स्कंधत्रयाधिष्ठितम् तत्कात्सनयोपनयस्य नाम मुनिभिः संकीर्त्यते संहिता। अस्यार्थो अस्ति यत् त्रिभिः स्कंधैः समन्विते ज्योतिष शास्त्रे विविधाः विषयाः वर्णिताः सन्ति। तेषां समेषां विषयाणाम् एकीकरणं कृत्वा ज्योतिषाचार्यैः मुनिभिः यदभिधानं प्रदत्तं तदेव संहिता इत्युच्यते। ग्रहाणां सामूहिक प्रभावो येन ज्ञायते स एव भागः संहिता उच्यते। संहिता ग्रंथेषु राष्ट्र विषयकानि शुभाशुभ फलानि ज्ञायन्ते। सिद्धांत होरयोः एकत्र वर्णनम् एव संहिता उच्यते। ज्योतिष शास्त्रस्य संहिता भागः प्राणिमात्रे ग्रह प्रभावं काल स्थितिं च निरूपयति। संहिता भागः सिद्धांत भागादपि प्राचीनतरो अस्ति। संहिता भागस्य पर्याप्ता सामग्री वैदिक साहित्ये समुपलभ्यते। वस्तुतो वेदाः यज्ञ प्रयोजकाः सन्ति। अतो वेदेषु यत् किंचिदपि उक्तं तत् यज्ञार्थमेव उक्तम् अस्ति। अतो यज्ञ निमित्तम् उपयुक्त काल ज्ञानाय ज्योतिष शास्त्रं प्रवर्तितम्। ज्योतिष शास्त्रं काल ज्ञान शास्त्रम् अपि उच्यते। काल ज्ञानं संहिता भागेनैव स्पष्टतया क्रियते। तेन प्रथमं संहिता एव प्रचलिता आसीत्। तदनन्तरं विशिष्ट ज्ञानाय संहिता भागात् सिद्धांत भागः पृथक् कृताः। होरा भागस्तु सर्वेष्वपि अर्वाचीनाः। यद्यपि पश्चाद्वर्ती काले संहिता भागे मुहूर्त विषयः एव अवशिष्टः आसीत् तथापि इदम् अस्य यथार्थ रूपं नास्ति। संहिता काले अपि इदं दृश्यते यत् प्रत्येक कर्म निमित्तं शुभ मुहूर्तः आवश्यको यतो हि शुभे मुहूर्ते विहितं कर्म शुभ फलं ददाति अशुभे मुहूर्ते विहितं कर्म अशुभं फलं ददाति। संहिता स्कंधे ग्रहचारः वर्ष लक्षणं तिथिः दिनं नक्षत्रं योगः करणं मुहूर्तः उपग्रहा सूर्य संक्रांतिः ग्रह गोचरं चंद्र तारकाणां बलाबलं संपूर्ण लग्नानां ऋतु दर्शनस्य विचारः गर्भाधानं पुंसवनं सीमंतोन्नयनं जातकर्म नामकरण अन्नप्राशनं चूड़ाकरणं करणवेधः उपनयनं क्षुरिका बंधनं समावर्तनं विवाह प्रतिष्ठा गृह लक्षणं यात्रा गृह प्रवेशः तत्काल वृष्टि ज्ञानं कर्म वैलक्षण्यम् उत्पाद लक्षणं चेत्यादिकाः विषयाः प्रामुख्येन वर्ण्यन्ते यदुक्तमस्ति। संहिता शास्त्र रूपं च ग्रहचारोऽब्द लक्षणं तिथि वासर नक्षत्र योग तिथ्यर्ध संज्ञकः मुहूर्तोपग्रह सूर्य संक्रांतिर्गोचरः क्रमात् चंद्र ताराबलं चैव सर्वलग्नार्थबाह्वयः आधान पुंस सीमंत जातनामान्न भुक्तयः चौलं कर्णच्छिदा मौंजी क्षुरिका बंधनं तथा समावर्तन वैवाह प्रतिष्ठा सद्म लक्षणं
यात्रा प्रवेशनम सद्यो वृष्टिः कर्म विलक्षणम् उत्पात लक्षणं चैव सर्वं संक्षेप्तो ब्रुवे इति नारद पुराणे विवर्णितम् अस्ति। सामान्यतः संहिता शास्त्रे सूर्यादीनां विशेषेण नक्षत्रेण सहोदये सति प्राणिषु संभावी प्रभावो निरूप्यते। ग्रहकृत परिवर्तनं वर्षादि योगाश्च अत्र मुख्य रूपेण वर्ण्यन्ते। पृथक् शास्त्र रूपेण संहिता भागस्य कदा उदयः संजातः अस्मिन् विषये स्पष्टतया नैव वक्तुं शक्यते। बृहत् संहिताकारः ब्राह्ममिहिरः स्वपूर्ववर्तीनां गर्ग पराशर असित देवल वृद्ध गर्ग कश्यप भृगु वशिष्ठ बृहस्पति मनु मय सारस्वत ऋषि पुत्रादीनाम् आचार्याणां संहिताकारत्वेन स्मरणं करोति। तत्तत् स्थलेषु भट्टोत्पलः व्यास भानुभट्ट विष्णुगुप्त विष्णुचंद्र यवन रोम सिद्धासन भद्रबाहु नंदी नग्नजितादीन प्रमुखान् संहिताकारान् प्रसंगानुसारं स्मरति। उपर्युक्तानाम् एतेषाम् आचार्याणां ग्रंथाः सम्प्रति अनुपलब्धाः सन्ति। सम्प्रति नारद संहिता, पाराशर संहिता, गर्ग संहिता, भृगु संहिता, काश्यप संहिता, वशिष्ठ संहिता चेति ग्रंथाः प्राप्यन्ते। ये बृहत् संहितातः पूर्ववर्तिनः सन्ति। संहिता स्कन्धस्य महत्त्वम्। ज्योतिष शास्त्रस्य संहिता स्कन्धे ज्योतिष संबद्धाः समेपि विषयाः निरूप्यन्ते। यः संहिता स्कन्धस्य अध्ययनं करोति स दैवज्ञः दैववित् वा भवति। यो दैवज्ञः गणितहोराशास्त्रेण साकं संहिता शास्त्रस्य ज्ञानमपि करोति सः सांवत्सर इति कथ्यते। ज्योतिष शास्त्रे सांवत्सरस्य अधिकमेव महत्त्वं विवर्णितम् अस्ति। बृहत् संहितायां सांवत्सर सूत्राध्याये सांवत्सरस्य लक्षणम् उच्यते। यथा तत्र ग्रह गणिते पौलिश रोमक वशिष्ठ सौर पैतामहेषु पंचस्वेतेषु सिद्धांतेषु युग वर्षायन ऋतुमास पक्षाहोरात्र याम मुहूर्त नाड़ी प्राण त्रुटि त्रुट्याद्य व्यवादिकस्य कालस्य क्षेत्रस्य च वेत्ता इति बृहत् संहितायां विवर्णितम् अस्ति। सूर्या चंद्रमसोश्च ग्रहणे ग्रहणादि मोक्ष काल दिक् प्रमाण स्थिति विमर्द वर्णादेशानाम् अनागत ग्रह समागम युद्धानाम् आदेष्टा सांवत्सरः। सांवत्सरः पौलिस रोमक वासिष्ठ सौर पैतामह सिद्धांतेषु प्रतिपादितानां युग वर्ष अयन ऋतु मास पक्ष अहोरात्र प्रहर मुहूर्त प्राण त्रुटि त्रुट्यव्यवादीनां काल भागानां ज्ञाता स्यात्। अपि च भगण राशि अंश कला विकलादीनां क्षेत्राणां ज्ञाता भवेत्। सूर्य चंद्रमसोः ग्रहण विषय सम्यक्तया जानीयात्। ग्रहणस्य प्रारंभकालः मध्यकालः मोक्षकालश्च तेन स्पष्टतया ज्ञातव्याः। ग्रहणस्य दिग्ज्ञानं प्रमाणं स्थितिः विभेदः वर्णः देशश्च तेन ज्ञातव्याः। भावि काले ग्रहाणां समागमेन जायमानानां शुभाशुभ फलानां ज्ञानं ग्रह युद्ध ज्ञानं च तस्य भवेत्। अनेन स्पष्टि भवति यह समस्त संहिता पदार्थ ज्ञानेन परिपूर्णो भवति सः दैवज्ञः सांवत्सर इति उच्यते। सांवत्सरस्य महत्त्वं वर्णयन् आचार्य ब्राह्ममिहिरः कथयति। मुहूर्त तिथि नक्षत्रं ऋतवश्चायने तथा सर्वाण्येवाकुलानि स्युर् न स्यात् सांवत्सरो यदि तस्माद् राजाधिगन्तव्यो विद्वान् सांवत्सरो अग्रणीः जयं यशः श्रियं भोगान् श्रेयश्च समभीप्सता इति बृहत् संहितायां सांवत्सर सूत्राध्याय विवरणितम् अस्ति। सांवत्सरस्य अभावे मुहूर्त तिथि नक्षत्र ऋतु अयनादीनां समेषां ज्ञानम् आकुली भवति। उचित काल ज्ञानाभावे लौकिकानि सर्वाण्यपि कार्याणि सम्यक्तया विधातुं न शक्यन्ते। जयं श्रियं यशः
भोगं च इच्छता राज्ञा स्वसभायां सांवत्सरः अवश्यमेव संस्थापनीयः आदरणीयश्च। संहिता पदार्थानां सम्यक्तया ज्ञानं यः करोति सदैव चिन्तको भवति। यथा संहितापारगश्च दैव चिन्तको भवति। एतत् अभिवर्णनेन ज्योतिषशास्त्रस्य संहितास्कन्धस्य महत्त्वं ज्ञातुं शक्यते। संहितास्कन्धे वर्णविषयाः। संहिताशास्त्रे सूर्यादीनां ग्रहाणां विशेषनक्षत्रेण साकम् उदये सति प्राणिषु सञ्जायमान प्रभाव विश्लेषणं क्रियते। अस्मिन् मुहूर्तज्ञानं मुख्यरूपेण क्रियते। नारद संहितायां वर्णविषयाः निरूप्यन्ते। यथा संज्ञाः युक्ताः समस्ताश्च सम्यक् ज्ञात्वा पृथक् पृथक् शास्त्रोपनयनाध्यायो ग्रहचारो अब्दलक्षणम् तिथिर्वारं च नक्षत्रं योगं तिथ्यर्धसंज्ञकम् मुहूर्तोपग्रहो अर्कस्य संक्रांतिर्गोचरस्तथा चंद्रताराबलाध्यायः सर्वलग्नार्तबाह्वयः आधानपुंसीमन्तो जातनामान्नभुक्तयः चौलांकुरार्पणं मौञ्जी छुरिकाबन्धनं क्रमात् समावर्तनं वैवाह प्रतिष्ठा सद्मलक्षणम् यात्रा प्रवेशनं सद्यो वृष्टिकूर्म विलक्षणम् उत्पात लक्षणं शांति मिश्रकं श्राद्ध लक्षणम् इति नारद संहितायां वर्णितम् अस्ति। संहिता विषयाः वर्ण्यन्ते। यथा शास्त्रोपनयनं ग्रहचारः संवत्सर फलानि तिथयः वाराः नक्षत्राणि योगाः करणानि मुहूर्ताः उपग्रहादयः सूर्य संक्रमणं ग्रह गोचरं चंद्र ताराबलं द्वादश लग्नाः ऋतवः रजस्वला आधानं पुंसवनं सीमंतं जात कर्म नामकरणम् अन्नप्राशनं चौलकर्म अंकुरार्पणं मौंजी बंधनं छुरिका बंधनं चेति बृहत् संहितायाम् आचार्य ब्राह्ममिहिरेण संहिता विषयाः उक्ताः सन्ति। यत्रैते संहिता पदार्थाः दिनकरादीनां ग्रहाणां चारास्तेषु तेषां प्रकृति विकृति प्रमाण वर्ण किरण द्युति संस्थानास्तमनोदय मार्ग मार्गांतर वक्रानुवक्र रक्ष ग्रह समागम चारादिभिः फलानि नक्षत्र कूर्म विभागेन देशेष्वगस्त्यचाराः सप्तर्षि विचाराः ग्रह भक्तयो नक्षत्र व्यूह ग्रह सिंगाटक ग्रह युद्ध ग्रह समागम ग्रह वर्षफल गर्भ लक्षण रोहिणी स्वात्याषाढ़ी योगाः सद्यो वर्ष कुसुमलता परिधि परिवेश परिघ पवनोल्कादिग्दाः क्षिति चलन संध्या राग गंधर्व नगर रजो निर्घातार्घकांडस्य अर्घकांडस्य जन्मेन्द्र ध्वज इंद्रचाप वास्तु विद्यांग विद्या वायस विद्यांतर चक्र अश्वचक्र वात चक्र प्रासाद लक्षण प्रतिमा लक्षण प्रतिष्ठापन वृक्षायुर्वेदो उद्गार्गल नीराजन खंजन कोतपात शांति मयूर चित्रक वृत कंबल खड़ग पट्ट कृक वाकु कूर्म गो अजास्व अश्वेभ पुरुष स्त्री लक्षणान्यतः पुरश्चिंता पिटक लक्षणोपान छेद वस्त्र छेद चामर दंड शयनासन लक्षण रत्न परीक्षा दीप लक्षणम दंत काष्ठाद्याश्रितानि शुभाशुभानि निमित्तानि सामान्यानि जगतः प्रतिपुरुषं पार्थिवे च प्रतिक्षणम् अनन्य कर्माभियुक्तेन दैवज्ञेन चिन्तयितव्यानि न चैकाकिना शक्यन्ते अहर्निशम् अवधारयितुं निमित्तानि तस्मात् सुभृतेनैव दैवज्ञेन अन्येऽपि तद् विदश्चत्वारः कर्तव्याः तत्रैकेनैन्द्री चागनैः च दिगवलोकयितव्या तत्रैकेनैन्द्री चागनैः च दिगवलोकयितव्या
याम्या नैरृति चान्ये नैव वारुणी वायव्य चोत्तरा चैषानि चेति यस्मादुल्कापातादीनि शीघ्रम अपगच्छन्तीति तस्याश्चाकार वर्ण स्नेह प्रमाणादि ग्रह रक्षोपघातादिभिः फलानि भवन्ति इति बृहत् संहितायां सांवत्सर सूत्राध्याय विस्तरेण प्रतिपादितम् अस्ति। अर्थात सूर्यादि ग्रहाणां संचारे तस्मिन् ग्रहाणां स्वभावः विकारः बिंब प्रमाणं वर्णः रश्मयः द्युतिः संस्थानम् अस्तोदयं मार्ग मार्गान्तर वर्णनम् नक्षत्रैः साकं ग्रहाणां समागमः ग्रहाणां चारः नक्षत्र विभाग द्वारा निर्मितेन कूर्म चक्रेण देशानां शुभाशुभ फल ज्ञानम् अगस्त्य मुनेः संचारः सप्तर्षीणां संचारः नक्षत्राणां व्यूहः ग्रह संगाटकं ग्रह युद्धं ग्रह समागमः वर्षपतेः फलं गर्भलक्षणं रोहिणी योगः स्वाति योगः आषाढ़ी योगः सद्यो वर्षणं कुसुमलता लक्षणं वृक्षाणां पुष्प फलोत्पत्ति द्वारा लौकिक शुभाशुभ ज्ञानम परिधिः परिवेशः वायु लक्षणम उल्कापातः दिग्दह लक्षणम भूकंपनम संध्या लालिमा गंधर्व नगर लक्षणम धूलि लक्षणम निर्घात लक्षणम अर्घकांडः अन्नोत्पत्तिः इंद्रध्वजस्य इंद्रधनुषश्च लक्षणम वास्तु विद्या अंग विद्या वायस विद्या अंतरचक्रम मृगचक्रम अश्वचक्रम वातचक्रम प्रासाद लक्षणम प्रतिमा लक्षणम प्रतिमा प्रतिष्ठा वृक्षाणां चिकित्सा जलोपलब्धि वर्णनम नीराजनम खंजन लक्षणम उत्पातानां शांतिः मयूर चित्रकं चेत्यादयो विषयाः विवर्णिताः सन्ति। अन्येपि बहवो विषयाः वर्णिताः सन्ति किंतु विस्तर भयात् तेषां व्याख्यानम् अत्र नैव कर्तुं शक्यते। अद्भुत सागर ग्रन्थेऽपि बृहत् संहिता इव विषयाः विवर्णिताः सन्ति। अत्र बहवो नवीनाः विषयाः अपि संगृहीताः यथा अंतरिक्षाश्रयाः भूम्याश्रयाश्च बहवः अद्भुतरूपाः उत्पाताः सोपपत्तिकं विवर्णिताः तेषां शान्तेः उपायश्च वर्णितः। तत्र दिव्याश्रिताः अंतरिक्षाश्रिताः भौमाश्रिताश्च विविधोत्पाताः वर्णिताः। दिव्याश्रिताः यथा सूर्य चंद्र राहु भौम बुध गुरु शुक्र शनि राहु केतु ध्रुवादीनां आवर्ताः ग्रह युद्धोत्पाताश्च सप्रपंचम विवर्णिताः सन्ति। अंतरिक्षाश्रिताः यथा प्रतिसूर्य इंद्रधनु रश्मिदंड गंधर्व नगर विद्युद्वात मेघ मेघगर्भ प्रवर्षणातिवृष्टि अनावृष्ट्यादिकाः विषयाः सविस्तरं निरूपिताः सन्ति। भौमाश्रिताः यथा भूकंप जलाशयाग्नि दीप देव प्रतिमा शुक्र ध्वज स्त्री पुरुष दर्शन इत्यादयाः विविधाः विषयाः निरूपिताः सन्ति। भौमाश्रिताः अन्येऽपि विशिष्टाः विषयाः वर्णिताः सन्ति। विस्तरभयात् तेषां समेषामपि साररूपम् अत्र उपस्थाप्यते। ग्रहाणां चारः बृहत् संहितायां सर्वप्रथमं ज्योतिषस्य स्वरूपं ज्योतिर्विदः लक्षणं चाविधाय सांवत्सर वर्णनं कृतमस्ति। अनन्तरम् आदित्यादि ग्रहाणां संचरणं तेषां संचरणेन जायमानानां फलानां फल विवेचनं विस्तरेण कृतमस्ति। इत्थमेव नारद संहितायां समेषां ग्रहाणां चारस्तेषां राशिगतं फल विवेचनं च कृतमस्ति। संवत्सर निरूपणम् नारद संहितायां प्रभवादयाः षष्ठी संख्याकाः संवत्सराः वर्णिताः सन्ति। तेषां फल विवेचनं विशिष्ट रूपेण कृतमस्ति। तिथ्यादि निरूपणम् तिथीनां वर्णनं विशिष्टतया कृतमस्ति। तिथि स्वामिनां कथनं तिथीनां नन्दादि संज्ञाः प्रतिपदादिषु तिथिषु करणीय कृत्यानि क्षय तिथि वृद्धि तिथि निषेधश्चाभिवर्णिताः सन्ति। आदित्यादि वाराणां निरूपणं तत्तद्वारेषु विहिता अविहित कर्म निरूपणं अश्विन्यादि नक्षत्राणां वर्णनं योग निरूपणं संक्रांति विचारः मेषादि लग्न विवेचनं गर्भाधानादि निरूपणं च विस्तरेण प्रतिपादिताः सन्ति। वास्तु विधानम् संहिता ग्रंथेषु वास्तु विधाने भूमि निरूपणाद् आरभ्य भवन निर्माण पर्यन्तं समेऽपि विषयाः सप्रपंचं प्रतिपादिताः सन्ति।
गवादि लक्षण निरूपणम। संहिता ग्रंथेषु गो लक्षणम, अश्व लक्षणम, स्वलक्षणम, कुक्कुट लक्षणम, कूर्म लक्षणम, छाग लक्षणम, हस्ति लक्षणम, पुरुष स्त्री लक्षणम चेत्यादयो विषयाः विस्तरेण निरूपिताः सन्ति। इत्थं समयेऽपि उपयोगिनो विषयाः संहिता ग्रंथेषु विवरणिताः प्राप्यन्ते। संहिता स्कन्धस्य आचार्याः। ज्योतिष शास्त्रे संहिता भागः सर्वेष्वपि स्कन्धेषु प्राचीनतमो अस्ति। बृहत् संहिताकारः स्वपूर्ववर्तिनः आचार्यान् स्मरति। तेषां नामानि सन्ति गर्ग, पराशर, सित, देवल, वृद्ध, गर्ग, कश्यप, भृगु, वशिष्ठ, बृहस्पति, मनु, मय, सारस्वत, ऋषिपुत्रादयः इति। बृहत् संहितायां विवृतौ भट्टोत्पलाः, व्यास, भानुभट्ट, विष्णुगुप्त, विष्णुचंद्र, यवन, रोम, सिद्धासन, भद्रबाहु, नंदी, नगनजित आदीन आचार्यान् प्रसंगानुसारं स्मरते। एतेषाम् आचार्याणां ग्रन्थास्तु नैव उपलभ्यन्ते, किन्तु बृहत् संहिता ग्रन्थात् पूर्ववर्तिनः नारद संहिता, पाराशर संहिता, गर्ग संहिता, भृगु संहिता, काश्यप संहिता, वशिष्ठ संहिता चेत्यादयाः ग्रन्थाः प्राप्यन्ते। संहिता स्कन्धस्य विशिष्टाः ग्रन्थाः। संहिता स्कन्धे नारद संहिता, बृहत् संहिता, अद्भुत सागरः, रत्नकोशः, राजमार्तण्डः, व्यवहार प्रदीपः, ज्योतिर्विदाभरणं, विवाह वृंदावनम, विवाह पटलाः, मुहूर्त तत्त्वं, मुहूर्त मार्तण्डः, मुहूर्त चिंतामणिः, मुहूर्त चूड़ामणिः, मुहूर्तमाला, मुहूर्त कल्पद्रुमः, मुहूर्त दीपकः, कल्पलता, मुहूर्त गणपतिः, मुहूर्त सिंधु, नरपति जयचर्या, स्वरोदयः, समरसारः, बृहद वास्तुमाला, गृह रत्न विभूषणं चेत्यादिकाः ग्रन्थाः प्राप्यन्ते। एतेषु नारद संहिता, बृहत् संहिता, अद्भुत सागरश्च प्रामुख्येन गृह्यन्ते। नारद संहितायां ज्योतिष शास्त्रस्य अष्टादश प्रवर्तकाचार्येषु देवर्षि नारदः प्रामुख्येन गृह्यते। देवर्षि नारदेन ज्योतिष शास्त्रस्य स्कन्धत्रयम् अवलम्ब्य ग्रन्थाः विरचिताः सन्ति। नारद संहिता तेषु अन्यतम ग्रन्थो अस्ति। नारद संहितायां पंचाशत् संख्याकाः अध्यायाः सन्ति। तत्र प्रथमे अध्याये ज्योतिष शास्त्रस्य विषय निर्देशः कृतो अस्ति। मंगलाचरणानन्तरम् अष्टादश ज्योतिष शास्त्र प्रवर्तकाः आचार्याः तत्र विवरणिताः सन्ति। यथा ब्रह्मा, सूर्यो, वसिष्ठो, अत्रि, मनुः, पौलस्त्य, मरीचिरंगिरा, व्यासो, नारदः, शौनको, भृगुः, च्यवनो, यवनो, गर्गः, कश्यपश्च पराशरः, अष्टादशैते गंभीराः ज्योतिः शास्त्र प्रवर्तकाः। ततश्च ज्योतिष शास्त्रस्य सिद्धान्तः संहिता होरा चेति त्रयाणां स्कन्धानां निरूपणं कृतम् अस्ति। ज्योतिष शास्त्रस्य वेदांगत्व निरूपणं कृत्वा ग्रन्थे निरूप्यमाणाः विषयाः वर्णिताः सन्ति। संज्ञा हि युक्ताः समस्ताश्च सम्यक् ज्ञात्वा पृथक् पृथक् शास्त्रोपनयनाध्यायो एवं नारद संहितायां तत्र प्रतिपादितम् अस्ति। ज्योतिर्विदो लक्षणम् उक्त्वा ग्रहचारः, संवत्सर निरूपणं, तिथि वार नक्षत्र योग करण निरूपणं, संक्रांति गोचर चंद्र ताराबल सर्व लग्न संस्कार वास्तु यात्रा उत्पात श्राद्धादि निरूपणं च विहितानि सन्ति। बृहत् संहिता। बृहत् संहिता बाराही संहितापि उच्यते। वराहमिहिरः अस्य प्रणेता अस्ति। अस्य ग्रन्थस्य भट्टोत्पलकृता विवृत्ति व्याख्या प्रमुखा अस्ति। ग्रन्थस्य आदौ भगवतः सवितुः नमस्कृतिं विधाय ज्योतिष शास्त्रस्य स्कन्ध विभागः कृतो अस्ति। संवत्सर निरूपणं, होरा शास्त्र विषय विवेचनं, संहिता पदार्थ निरूपणं, आदित्यादि ग्रहाणां संचरणं च विविक्तानि सन्ति। भूकंप लक्षणं, उल्का लक्षणं, प्रासाद लक्षणं, गवादि लक्षणं, ग्रह गोचर निरूपणं च कृतानि सन्ति। वस्तुतः ज्योतिः शास्त्रम् अनेक भेद विषयं स्कन्धत्रयाधिष्ठितम्। तत्कात्स्नयोपनयस्य नाम मुनिभिः संकीर्त्यते संहिता। बृहत् संहिता ग्रन्थात् प्रागपि विविध विषयेषु ग्रन्थाः प्रणीताः आसन्।
यतो हि वराहमिहिरः बृहत्संहिता ग्रन्थे तत्तत् स्थलेषु पराशरादीन् आचार्यान् स्मरति, किन्तु आचार्याणाम् एतेषां ग्रन्थाः नैव प्राप्यन्ते। अत्र अनुमातुं शक्यते यत् ब्रह्मणा उक्तं ज्योतिषशास्त्रं विविधासु शाखासु प्रसृतम् आसीत्। शाखानुकूलं ऋषीणाम् अभिमतानि आसन्। सर्वेषां मतानि संगृह्य बृहत्संहितायाम् उपस्थापितानि वराहमिहिरेण इति। अद्भुत सागरः। अद्भुत सागरे ज्योतिष विषयाः अद्भुत रूपेण वर्णिताः सन्ति। अयं ग्रन्थः वङ्गदेशीय ज्योतिर्विदा लक्ष्मणसेनेन प्रारब्धः, तत्सुतेन बल्लालसेनेन 89 शकाब्दे परिपूरितः। ग्रन्थेऽस्मिन् बृहत्संहितावत् एव विषयाः विवरणिताः सन्ति। केचनान्येऽपि विषयाः समुपस्थापिताः ये बृहत्संहितायां नैव विविक्ताः सन्ति। व्यवहारप्रदीपः मुहूर्तविषयकः ग्रन्थो अस्ति। अस्य प्रणेता पद्मनाभ मिश्रः अस्ति। व्यवहारप्रदीप ग्रन्थे बहवः पूर्ववर्तिनः आचार्याः तद्ग्रन्थाश्च स्मर्यन्ते। ग्रन्थेऽस्मिन् विविध मुहूर्तानां वर्णनं विशिष्टतया कृतमस्ति। ज्योतिर्विदाभरणम् इति ग्रन्थोऽपि मुहूर्तविषयको अस्ति। ग्रन्थोऽयं कालिदास प्रणीतः अस्ति। ग्रन्थे एव उक्तं यत् कलिगत 68+300तमे वर्षे रघुवंशादि काव्य प्रणेता कालिदासः ग्रन्थमिमं विरचितवान्। ग्रन्थोऽयं कल्पना प्रधान ग्रन्थो अस्ति, किन्तु अत्र निरूपिताः विषयाः प्रामाणिकतां वहन्ति। मुहूर्तमार्तण्डः। अयं ग्रन्थो नारायणेन 93+1500 अभितः प्रणीतः। अयं ग्रन्थः अधिकमेव लोकप्रियः सर्वत्र प्राप्यश्च। ग्रन्थेऽस्मिन् 10 संख्याकानि प्रकरणानि सन्ति, यथा त्याज्य प्रकरणं, नक्षत्र प्रकरणं, संस्कार प्रकरणं, विवाह प्रकरणं, अग्न्याधान प्रकरणं, यात्रा प्रकरणं, मिश्र प्रकरणं, गोचर प्रकरणं, संक्रांति प्रकरणं, अनध्याय प्रकरणं चेति। बृहद्दैवज्ञ रंजनम। ग्रन्थोऽयं काशी नरेशाश्रय प्राप्तेन पंडित रामदीन महोदयेन विरचितः। अत्र ग्रन्थे बृहत्संहितायाः वचनानि उद्धृतानि सन्ति। नरपति जयचर्या स्वरोदयः। नरपति नामकेन दैवज्ञेन 97+सहस्रमितशकाब्दम् अभितः अयं ग्रन्थः विरचितः। ग्रन्थेऽस्मिन् 6 संख्याकाः अध्यायाः सन्ति। शास्त्र संग्रह, मात्रा स्वर, 12 वार्षिक, आदिस्वर, चक्रबन्ध, भूबल शान्त्याख्या इति अस्य प्रतिपाद्याः विषयाः। टोडरानन्दः। 2सप्तत्यधिक-1510तमे ईस्वीये वर्षे राज्ञः अकबरस्य शासनकाले प्रधानमन्त्री टोडरमल्लेन विदुषां संगोष्ठी समायोजिता। शास्त्र चर्चा काले उपलब्ध शास्त्राणां मूलवचनानि संगृह्य एकः ग्रन्थो विरचितः। ग्रन्थेऽस्मिन् ज्योतिष संबद्ध वचनानां विशिष्ट संग्रहो वर्तते। स एव ग्रन्थः टोडरानन्द इति नाम्ना लोके व्यवह्रियते। वस्तुतः त्रिस्कन्धात्मके ज्योतिष शास्त्रे संहिता स्कन्धः प्राचीनतमो वर्तते। संहिता स्कन्धे ज्योतिष शास्त्रस्य समेऽपि विषयाः विस्तरेण प्रतिपादिताः सन्ति। शास्त्रस्य अस्य स्कन्धत्रयात्मकस्य यत् स्वरूपम् अस्माभिः ज्ञायते, तत्र संहिता स्कन्धस्य मुख्यत्वं तत्र सर्वैरेव स्वीक्रियते। अस्य संहिता स्कन्धस्य विकासक्रमः वस्तुतः ज्योतिषशास्त्रस्य विकासक्रमः। मया अद्यतनीये पाठ्यांशे संहिता विषयक ग्रन्थानां यत् निरूपणं कृतमस्ति, अथ च तेषां ग्रन्थानां ये रचनाकाराः तेषां
यह परिचयः उपस्थापिताः तेन ज्ञायते यत् शास्त्रस्यास्य अविच्छिन्न परंपरा निरंतर अभिवृद्धिं गतवती। संहितास्कन्धस्य विषयाणां संक्षिप्तं विवरणम् अत्र मया प्रकटीकृतम्। संहितास्कन्धस्य विशिष्ट ग्रन्थाः अपि विवर्णिताः। केषाञ्चन विशिष्ट संहिता आचार्याणां परिचयः समुपस्थापिताः। अग्रिमे पाठ्यांशे ज्योतिष शास्त्रस्य होरास्कन्धस्य विकास क्रम विषये वयं पठिष्यामः। तावत्पर्यन्तं नमस्कारः, धन्यवादाः।